मित्रस्यं वरुणः शन्नो भवत्पर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसंस्थानः इत्युक्तशिक्षाध्यायः सहनौ विषः सहनौ ब्रह्मवर्चसम् अधातस्य संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिव्रतमध्यात्मां तामहासंहिता इत्याचक्षते अधादिलोकं पृथिवे पूर्वरूपं जौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्धानम् इच्छदिलोकम् अधादिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतस्सन्धानम् इच्छदिज्योतिषम् अधादिविद्यम् आचार्यः पूर्वरूपम् अन्तेव्यास्युत्तररूपम् विद्यात्सन्धिः प्रवचनकं सन्धानम् इत्यदिविद्यम् अधादिव्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रवचनकं सन्धानम् इत्यदिविद्यम् अधादिव्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रवचनकं सन्धानम् इत्यदिव्रजम् अधाध्यात्मम् अधराहनुः पूर्वरूपम् उत्तराहनुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यदिज्योतिषम् अधादिविद्यम् अधाध्यात्मामदराहनः पूर्वरूपम् उत्तराहनुत्तररूपं वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मामिति महासंहिताः एवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रतया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्चन्दसा वृषभो विश्वरूपः छन्दोऽप्यो अमृतात् सम्भवो वा समेन्द्रो मेधया स्पृणोदो अमृतस्य देवधारणा भूयादं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमां कर्णाभ्यां भूरिविष्णवम् ब्राह्मण ओषोषि मेधया आपिहितः सुतं मे गोपाय आवहं देवि तन्वाना कुर्वाणा तीरमात्मनः वासाकुंसि मम गावस्सन्नपाने सर्वदा ततो मे श्रियमावह लोमशां पशुभिः स्वाहा अमायं तब्रह्मधारिण स्वाहा विमायं तब्रह्मधारिण स्वाहा क्षमायं तब्रह्मधारिण स्वाहा यशोजने सानि स्वाहा श्रेयान्वस्यसौदानि स्वाहा तन्त्वाभगप्रविशाणि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रजागे निभगाहं त्वये मृजे स्वाहा यदा वः प्रवदायन्ते यदा माता अहज्जरम् एवं मां ब्रह्मधारिणः दादरायन्त सर्वतः स्वाहा प्रतिवेशोषि समावाहि प्रमापच्यस्व भोर्भुवस्सुवृति वा एताशिष्टा व्याहृतयः तासामुपस्मैतां जगत्ते महाचमस्य प्रवेदयते महा इति तब्रह्म अंगान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यौधौ लोकः मह इत्यादित्ये
आदित्येन वाव सर्वे लोका महीयन्ते भूर्तिवार्चः भो इति सामानि सुवृति जोगंसीमः इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते तावाय ताश्रश्चतुर्था चतुश्रश्चतुश्रो व्याहृदयः तायो वेदा स वेद ब्रह्मा सर्वैस्मै देवा बलिमावहन्तीं स येषान्तहृदयाकाशः तस्मिन्नयं पुरुषमनोमयः मृतो हिरण्मयः अंतरेण तालके एषस्तनैवावलम्बते सेन्द्रियोनिः यत्रासो केशान्तो विवर्धते विपोह्य शीर्षकपाले भोरित्यग्नौ प्रतिष्ठति भुवैति वायोसवरित्यादित्ये आप्नोति स्वराज्यम् आप्नोति वनस्पतिं वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानबोधे तत्ततो भवति आकाशशरीरम् आत्मा सत्यात्मा प्राणाराममानन्दं शान्ति समृद्धि अमृतम् इति प्राचीनयोग्योपास्वः पृथिव्यन्तरदिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधय वनस्पते आकाशात्मा इत्यधिभूतम् अधाध्यात्मा मदराहनः पूर्वरूपम् उत्तराहनोत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् वेदमानुचार्यो ॐ देव हृदं च स्वाध्यायप्रवदने च सत्यं च स्वाध्यायप्रवदने च शमश्च स्वाध्यायप्रवदने च दमश्च स्वाध्यायप्रवदने च अतिदयश्च स्वाध्यायप्रवदने च अग्निहोत्रं च स्वाध्यायप्रवदने च मानुषं च स्वाध्यायप्रवदने च मनुष्य स्वाध्यायप्रवदने च सत्यमिति सत्यवजारतीतरः इति तप इति तपो निष्ठा पौरुषष्टिः स्वाध्यायप्रवदने एवेति नागो मौद्गल्यः तद्दिस्तवस्य सिद्धितपः अहं वृक्षशरेरिव कीर्तिवृष्टिं गिरेरिव ऊर्ध्वपवित्रो वाजनीव स्वमृतमस्मि द्रविडकं सवर्चसं सुमेधा अमृतोक्षितिः इति त्रिशङ्कोरे दानुर्वचनं वेदमानुचार्यो अन्ते वासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्न प्रमदः आचार्यं प्रियं धर्मा वृत्तिमा प्रजातन्त्वं मां व्यवत्सेत्सि सत्यन्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवध्यानि कर्माणि तानि सेवितव्यानि नो यतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि एके चास्मस्ययागुंसो ब्राह्मणाः तेषां त्वयेशनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं ह्रियाधेयं भियाधेयं ह्रियाधेयं संविधाधेयं अधेयते कस्मचिकित्सा वा स्यादुर्तचिकित्सा वा स्यादेतत्र ब्रह्मणा सम्मर्षणः युक्ता युक्ता लोक्षाः धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तेषु वर्तेदाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एष तनुशासनम् एवमुपासितव्यम् एवमुदैतद्युवासं तद्दिस्तपस्य सिद्धितपः षण्णो मित्रस्यं वरुणः षण्णो भवत्पर्यमां षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वामेव प्रत्यक्षं ब्रह्मावादिशं प्रथमवादिशं सत्यमवादिशं तन्मामावेद तद्वक्तारमावीत् आवीन्माम् आवी वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यत्स भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा पदोज्जायाङ्गुश्च पौरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्द्वबुधैत्पुरुषः पादोश्येह भवात् पुनः ततो विश्वं जक्रामदे शासनानसने अभि तस्माद्विराड जायत
विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चाङ्गोमिमदः पुरः यत्पुरुषेण हविषा एव यज्ञमदन्वद वसन्तो अस्यासीदाद्यम् ग्रीष्मैद्मर्शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवा यद्यज्ञं तन्वानाः अबद्धं पुरुषं पशुं तं यज्ञं बरीषि प्रोक्षण्ये पुरुषं जातमक्रतः तेन देवा अयजन्त साध्य